गणेशाय नम श्री सरस्वत नम श्री नमः नम गुरुभ्यो नम वक्रतुंड महाकाय समप्रभ निर्घ्न कुर मे देस्यु सर्वदा गणनाथ सरस्वती रविशुक्र बृहस्पती पंचायता संस्मरे नं वेदवाणी प्रवर्त गुरुर्ब्रह्मा गुरुर्विष्णु गुरर्देव महेश गुरस्साक्षात्ब्रह्म तस्म श्रीगुरव नम ओंकार प्रौढ़मूल क्रम पदसहित्छंदम पुष्पो यजुरिखफल थर्वगन्धधानज्ञायां समेतो ईजमदुबगण सव्यम प्रभाते मध्ये सायं त्रिकालं सुचरित चरित पात गो वेदवृक्षा ओं भूर्भुवा स्वाहा हरि ओम गण गणपतिगु हवामहे प्रिया प्रियपतिगु हवामहे निधीनाधिपतिगु निधी हवामहे बसो मम आहमानी गर्भधमासी गर्भधम अम्बिकामन्त्रः अम्बे अम्बिकेम्बालिके न मानयति कश्चन स सत्यशवकाः सुभद्रिकाङ्काम्पीलवासिनिम् सन्ध्यामन्त्राः तत्रादौ तिलकमन्त्रः सौत्रः ओम् सुचक्षा अहमक्षिभ्यां भूया सग्गु सुवर्चा मुखेन सुश्रुतकर्णाभ्यां भूया सम् भस्मधारणमन्त्रः त्रायुखं जमदगनेहे कश्यपस्य त्रायुखं जद्येवे कुत्रायुखं तन्नो अस्तुत्रायुखम् शिखाबन्धनमन्त्रः मानस्तोकेतनये मान आयुखि मानो गोखुमानोऽश्वे खुरीरिखाः अब्बधीरे हविखमन्ताः सदमित्त्वा हवामहे वामहे रुद्राक्षधारणमन्त्रः त्र्यंबकंजाहे सुगंधि पुष्टिवर्धनम उर्बारुक बंधनान्मृतोर्मुयता गायत्री मंत्र मनसी पवित्रधारण मंत्र पवित्रे स्थो वैष्णव्यौ सवीतुर्वा प्रसव उत्पूम्यिद्रेण पवित्रेण सूर्य सेश्मी ते पवित्रपते पवित्रपूतमाने तच्छकेयम् मजनमंत्रा आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जो वा शिवतमो रसस्तस्य भाजयते ह उशतीरिव मातराः तस्मा अरङ्गमामवोजस्य क्षयाय जिन्वथ आपो जन यथा च नाः जलग्रहणनिषेचनमन्त्राः सुमित्रिया आप ओखधयाः सन्तु दुर्मित्रियास्तस्मै सन्तु जोस्मान्द्वेष्टिजञ्चब्बयन्द्विघ्माः अघमर्शनमन्त्राः द्रुपदादिव मुमुचा नास्विन्नाः स्नातोमलादिव पूतं पवित्रेणेवाजमापाः क्षुन्धन्तु मैनसाः ऋग्वेदीयमन्त्राः ऋतं च सत्यञ्चाभिद्धात्तपसोऽध्यजायत ततो त्यतत तत सुद्रर्णव सदर्णवादि संवत्सरो अजात विदधद विश्व मिशतो वशी सूर्या यथा धाता यथापूमकत दिवच पृथिवी चातरिक्षम स्वापस्थानंत्र उद्वयन्तमसस्परि स्वाहा पश्यन्त उत्तरं देवं देवत्रासूजमगन्मज्ज्योतिरुत्तमम् उदु यञ्जातवेदसन्देवं वहन्ति केतवाः दृशे विश्वाय सूर्यम् चित्रं देवानामुदगादनीकञ्चक्षुर्मित्रस्य वरुणस्याग्नेः आपराद्यावापृथिवी अन्तरिक्ष सूर्य आत्मा जगतस्तस्थुखश्च तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत् पश्येम शरदाः शतं जीवेम शरदाः शतघोश्रेणुयाम शरदाः शतं प्रब्रवाम शरदाः शतमदीनाः स्याम शरदाः शतं भूयश्च शरदाः शतात् गायत्री आवाहनमन्त्रः तेजोसी शुक्रमस्य मृतमसी धानासी देवय धृष्टन्दयजनमसी सूर्य प्रदक्षिणा ओम विश्वतक्षु विश्वतो मुखो विश्व तस्पात संबाभियांधमतिशंपत्रैर्द भूमिजन यप निवेदन मंत्र देवा गातु विदो गातुब्बी गातुमीत मनसस्पतइमंद जगस्वाहा वाते धा तर्पणंत्रा त्रधारण मंत्र पवित्रे स्थो वैष्णव्यौ सवीतुर्भा प्रसव उत्पूर्म्यिद्रेण पवित्रेण सूर्य सेश्मी तस् पवित्रपते पवित्रपूतम्छकेयम देव आवाहन मंत्रो विश्व देवास आगत श्रृणुता मइम्गु हवमें ऐदंबरेर्खीदत विश्व देवा मग्गु हवम में जेअरक्षे जीठ जे अग्निजिह्वा उत वाजजतरा जजतरा वरेहि खि मा दयध्वं पितृमन्त्राः उशन्तस्त्वानि धीमझुषन्ताः समि धीमहि आवह आवः अत्तवे उदीरतामवर उत्परास उन्मध्यमाः पितराः सोम्यासाः असुञ्ज ईयुरवृकारृतज्ञास्ते नो वन्तु पितरो हवेखु अङ्गिरसो नाः पितरो अथर्बाणो भृगवाः तेखाम्बय॒ सुमतौ ज॒ज्ञियानामपि भद्रे सौमनसे स्याम आयन्तु नः पितराः सोम्यासोऽग्निह्वात्ताः पथि॑भि॒र्दे॒वयानैः अस्मिन् स्वधया मदन्तो धिब्रुवन्तु ते वन्त्वस्मान् ऊर्जं वहन्तीरमृतं घृतं पयाः कीलालं परिसृतं स्वधास्थतर्पयत मे पितृन् पितृभ्यः पीत्रे स्वधायिभ्यः स्वधा नमः पितामहेभ्यः स्वधायभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायिभ्याः स्वधा नमः अक्षन् पितरोमि मदन्तपितरोति तृपन्तपितराः पितराः शुन्धद्वम् जे चेह पितरो जे चने जाऊँश्चिदमा जाऊ ऊच न प्रविधम तां वेत्थ जति ते जात वेद स्वधाजु सुकृतंजुख स्व मधुब्बाता ऋतायते मधुक्षरती सिंधवा माधवीर ना हां संत वो खड़ी ही मधुनक्तमुतो खसो मधु मत पार्थी वक्कू ना पिता माधुमानो अब्बनस्पतेर अस्तु सूरजा माधवीर गावो नमो वाहा पितरो रसाय नमो वा पितराः शोखाय नमो वा पितरो जीवाय नमो वाहा पितराः स्वधायै नमो वा पितरो घोराय नमो वाः पितरोमन्यवे नमो वाः पितराः पितरो नमो वो गृहान्नाः पितरो दत्तसतो पितरो पितरोदेक्मयि तद्वाः पितरोवा सः आधत्तपितरो कुमारं पुःकरसरजम्

इदं विष्णुर्विचकरमेत्रेधानिदधे पदं स मूढमस्यपाग्सुरे स्वाहा नमस्ते रुद्रमन्यव उतोता इखवे नमः बाहुभ्यामुत ते नमः मित्र चेखणी धृतो वो दस दुम चित्रश्रवस्तम इमं मे वरुणश्रुधी हव मदीया च मृणय तामस्युरा च केूर्योपा मौ अद्रेश्रमसिया के तबो अभिरश्मायोजनाओं अनु ब्राजन तो अग्नायोजथा उपायामग्रही तो सिसूर्जयत्वा ब्राजायिकते जो नहि सूर्जभ्राजिष्ठभ्राजिष्ठस्त्वं देवेख्वशिभ्राजिष्ठोऽहं मनुख्ये खु भूयासम् हुंसाः शुचिखद्वसुरन्तरिक्षसद्धोताभे नृखद्वर सदृतसद्व्योम सदब्जा गोजा जारेत ऋतजा अद्रिजा ऋतं बृहत् मुखविमार्जनमन्त्राः सम्पर्चसा पयसा सन्तनुभिरगन्महिमनसा शिवेन त्वष्टा सुदत्रोऽभिदधातुरायो नु विसर्जनमन्त्रः देवागातु विदो गातुं वित्त्वा गातुमितं मनसस्पत इमन्देवजज्ञ स्वाहा वा ते धाः दिग्रक्षणमंत्रा रक्षोहण बलगहन वैष्णवी दम हलग मुत्किरा जम मे निष्ठ्यो जमोनी चे दमहत बलगमुत्किरा जे समानो जम समानो निचखाने दमहन्तं बलगमुत्किरामि जे सबन्धुर्जम सबन्धुर्निचखाने दमहन्तं बलगमुत्किरामि जम्मे। सजातो जम सजातो निचखानोत्कृत्याङ्किरामि रक्षो हणो वो बलगहनाः प्रोक्षामि वैष्णवान् ouais रक्षो हणो वोब्लगहनो वनयामि वैष्णवान् रक्षो हणो वोब्लगहनो वस्त्रेणामिवैष्णवान् रक्षो हणौ वां बलगहना उप वैष्णवी रक्षो हनौ वाम्बलगहनौ पर्जुहामि वा वा वैष्णवी वैष्णवमसिब्ैष्णवैष्णवास्थ रक्षसाम्भागोऽसि निरस्तूं रक्ष इदमहग्गु रक्षो भीतिष्ठामीदमहग्गुं रक्षो वबाध इदमहग्गु रक्षो म॑न्तमो नयामि घृ॒ते नद्या वा॑पृथि॒वी प्रोणुवाथाम् वायो॒भ्ये स्तोकानाम॒ग्निरा॒ज्यस्य॒भेतु॒ स्वाहा॑ स्वाहा, स्वाहा कृते ऊर्ध्वनभसं मारुतं गच्छतम् रक्षोहाविश्वचरेखनिरभियो निमयोहते द्रोणे सदस्थमा सदत घ्नमन्त्राः कृणुकुवपाजाः प्रसीतिं न पृथिवीं इभेन त्रिख्वीमुप्रसिंद्रूणस्ता सिधरक्षसस्ठ तव भ्र स आशुया पतंत्यनुस्पृश्रृखता शोशुचा नह तपू्यग्ने जुह्वा पतंगान सन्दीसिख्वगुका प्रातिस्पशोभिस् श्रेजातूर्णीतामो भवापायुर्भिशो अस्या अदब्धाः जोनो दूरे अगशग्गू जो अंत्यगने माकिश्टे व्यथीरादधरेखित उदगने तिष्ठ परत्यातानुक्वान्य मित्रौ ओखता तिग्महेते जोनो अरातिग्गु समिधान चकरे नीचा तंधक्षत सन्न सुखकम ऊर्ध्वो भाव प्रतिविध्याद्य समादा अवस्थिरातनुहि जातु जूनांजामिमजामिं प्रमृणीहि शत्रून् अग्नेष्ट्वा तेजसादयामि मङ्गल मङ्गलमन्त्रपाठः आ नो भद्रा क्रतवो जंतु दब्धासो अपरीता स देवानो जथा सदमिद वृधे असन्न प्रायुवो रक्षितारो दिवे दिवे देवानां भद्रा सुमतिर्रेजूयतां देवा नाग्रातिरभिनो निवर्ततां देवानाग्सख्यमुपसेदिमावयन् देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वयानि विदाहुमहेब् भगन् मित्रमदितिं दक्षमश्रीधम् अर्जुमणं वरु॑णग् सोममश्विना सरस्वती नः शुभगामयस्करत् तन्नो अब्बातो मयो भुब्बातु भे खजन्तन्माता पृथिवी तत्पि॒ता द्यौः सोमसुतो मयो सुतोमयोभुवस्तदश्विना शृणुतन्धिष्ण्याजुवम् तमीशानञ्जगतस्तस्थुखस्पतिं धियञ्जिन्वमवसे हूमहेब्म् पुखानो जथाभेदसामसद्वृधे रक्षितापायुरदब्धाः स्व॒स्तये स्वस्ति न इन्द्रो वृद्धश्रवा हा स्वस्तिना हा पूखा बिश्ववेदा हा स्वस्तिनस्तारकशो अरिष्टने मि हि स्वस्तिनो ब्रह्मपतिर्दधातु प्रेक्षदशवा मारुता हा शुभं जावानो अभिदथे कुर्जमया अग्निजिह्वा मनवा सूर चक्षसो विश्व नो दवा अवसागमन भद्रं कर्णे श्रृणुयाम देवा भद्रम पश्येम क्षजत्रा स्थिस्तुषुवागुसनूिवशे महि॑दे॒वहितञ्जदायुः शतमिन्नु शरदो अन्तिदेवाजत्रा नश्चक्रा जरसन्तनूनाम् पुत्रासो जत्र पितरो भवन्ति मानो मद्यारीरिखतायुर्गन्तोः अदितिर्दयौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्राः विश्वेदेवा अदितिः पञ्च जना अदितिर्जात मदितिर्जनित्वं तं पत्नीभिरनुगच्छे मदेवाः

दौ शातिरक्षों शाति पृथिवी शातिरा शातिरोखधया शाति वनस्पत शांतिर्विश्वे दवा शातिर्ब्रह शाति शांती सर्वगो शाति शातिरव शाति समा शांतिरेधी जतो यतः समीहसे ततो नो अभयंकुरु शनह कुरु प्रजाभ्यो भयन्नः पशुभ्याः वरुण मंत्रः तत्त्वाजामि ब्रह्मणा वन्दमानस्तदाशास्ते जजमानोहविर्भिः अहेळमानोऽवरुणेह बोध्युरुष॒ग्ुं समान आयुः प्रमोखीः प्रतिष्ठामन्त्रः मनोज्योतिर्जुखतामाजस्य बृहस्पतिर्जज्ञमिमन्तनो त्वरिष्टं जज्ञु समिमं दधातु इह मादयन्तामों प्रतिष्ठ मार्जनमन्त्राः आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जो वा शिवतमो रसस्तस्य भाजयते हनाः उशतीरिव मातराः तस्मा अरङ्गमामवोजस्य क्षयाय जिन्वथ आो दीप स्वाहा दीपमंन्त्र अग्निज्योतिर्ज्योतिरि स्वाहा अग्निर्भर्चोज्योतिर्भर्चा स्वाहा सूर्जोभचोज्योतिर्भर्चा स्वाहा ज्योति ही सूर्जा सूर्जो ही स्वाहा आसन मंत्रौ तत्राद प्रथम मंत्र सौत्र ओ वरखमोस्म सनाद्यताव सूर्ज इमंतमिष्ठा जो मा कच्चाधा सती

मृतन्दिवि अर्घ मंत्रौ धामन्ते विश्वं भुवना समुद्रे हृदियन्तरायुखी अपामनी के सामिथे ज आभ्रेटस्तमश्या मम धूमन्तां ऊरमिम् कृपा दूरद्व उदयित पुरुखाः पादोस्ये हा भवत्पुनाः ततो भिक्वाम वक्रामत्साशनानशने अभि आचमनीय मंत्रौ इमम् ए वरुण श्रुधि हवमद्या च मृडय त्वमवस्युरा चके ततो अभिराड जाय तब्विराजो सजातो स जा तो अत्यचत पश्चाद भूमिमथो पुरा स्नान मंत्र तस्माद्यज्ञात सर्वभूता संभृत पशुंस्तांश्चक्रे वायव्यानारण्या ग्राम्याश्च जे पञ्चामृतस्नानमन्त्रौ पञ्चनद्याः सरस्वतीमपि सस्रोतसाः सरस्वती, सस्रोत सरस्वती तु पञ्चधासो देशे भवत्सरित गृते सीता मधुना समजताम विश्वे विश्वाइर देवाइर अनुमता मरुद्भी हि मधुना समजताम विश्वाइर देवाइर ऊर्जस्वती पयसा पिन्वमाना॒स्मान् पयसाभ्या वृत्स्व दुग्धस्नानमन्त्रः पयाः पृथि॒व्यां पयओखधि खुपयो दिव्यन्तरिक्षे पयो धाः पयस्वतीः प्रदिशाः सन्तु दधिक्रावणो दधिवणोऽकारि खञ्जिष्णो रष्श्वस्य अब्बाजिनाः सुरभिनो मुखाकरत्प्रण आयुगुखिता रिखत इति दधिस्नानमन्त्रः अथ घृतस्नानमन्त्रौ घृत मिमीक्षे घृतम सेजो निर्घृृते श्रि तो घृतम धाम अनुवधम स्व स्वातम वृख भक्षि हव्यम घृतृत ग्रेत पावा पिबतबसाम्बसा पावानाः पिबतान्तरिक्षस्य हविरसि स्वाहा दिशाः प्रदिश आदिशोऽविदिश उद्दिशो दिग्भ्याः स्वाहा मधुस्नानमन्त्राः मधुक्वातारिताय मधुक्षरन्ति सिन्धवाः माधवीर ना हा संत वो खसो मधु मत पार्थी वक्कू रजा माधु दियाऊ रस्तु पिता माधु मानो अस्तु सूरजा माधवीर गावो शर्करास्नानमन्त्रः अपाग्गुरसमुद्वयसज्ञुं सूर्ये सन्तग् समाहितम् अपाग्गुरसस्य रसस्यजो रसस्तम्भो गृह्णाम्युक्तममुपयाम गृहीतोऽसीन्द्राय त्वा जुष्टं ग्रंथा में कथे जो निरिंद्रायत्वा जुष्टतमं गंधोदकस्नानमंत्रहा गंधर्वस्वा विश्वावसु हूँ परिधातु विश्वस्यारिष्टयी जजमानस्य परिधीरस्य गनीरीड़ा इडीता हा अगूँशुना ते अगूसु प्रचता परु गंधस्ते सोममतु मदा रो अच्युता शुद्धोदक स्नात्र शुद्धवाला सर्वशुद्धवालो मणिवालस्त आश्विनाश्येताश्येताक्ष ऋणस्ते रुद्राय पशुपतये कर्णाजामा अवलिप्ता रौद्रा रूपाः पार्जन्याः वस्त्रमन्त्राः सुजातो ज्योतिखासहशर्मथमासदत् स्वाहा

उश्रेयान् भवति जायमानः तन्धीरासः कवय उन्नयन्ति स्वाध्यो मनसा देवयन्तः यज्ञोपवीतमन्त्रौ यज्ञोपवीतं परमं पवित्रं सहजं पुरस्तात् आयुष्यमग्र्यं प्रतिमुञ्च शुब्रं। यज्ञोपवीतं बलमस्तु तेजः यज्ञोपवितमसि यज्ञस्य वा यज्ञोपवीते नो पनैह्यामि तस्मादश्वा अजायन्तजे केचोभयादताः गावो रे तस्मात् रेतस्मात्तस्माज्जाता अजावयाः

तेन देवा अयज॑न्तसाध्या रेखयश्च जे अक्षतमन्त्रः अक्षन्नमीमदन्तजवप्रि॒या अधुखत अस्तोखतस्वभानवोऽभिप्रा मतीजो जान्विन्द्रते हरी पुष्पमन्त्रौ ओ प्रतिमो दध्वाम पुख्पावति ही प्रसुवारि ही अश्वाइवसज्जत्वारीर बीरुधाहा पार इष्णवाहा जत पुरुकाम मुखं कीमस्यासित किं बाहु? किमुरूपादा उच्येते दूर्वामन्त्रः काण्डात्काण्डात्प्ररोहन्तीपरुखाः परुखस्परि एवानो दूर्भे प्रतनुसहस्रेण शतेन च सुगन्धिद्रव्यमन्त्रः

धूरसि धूर्बधूर्बन्तं धूर्बतन् जोस्मान् धूर्बति तं धूर्बजम् बयन् धूर्बा महा देवा नाम सिब्बन्हिता मग्गू सस्नीतामं पप्रीतामञ्जुष्टातमं देवहु ब्राह्मणोऽस्य मुखमासीद्बाहूराजन्याः कृतः ऊरू तदस्य यद्वैश्याः पद्भ्याग् शूद्रो अजायत स्त्वा गायत्रेण छन्दसां गिरस्वद्ुरुद्रास्त्वा धूपयन्तु गिरस्वदादित्यास्त्वा धूपयन्तु जागते न त्वा देवा वैश्वानरा नुष्टुभे नुष्टुभेन दिन्द्रस्त्वा धूपयतु वरुणस्त्वा धूपयतु विष्णुस्त्वा धूपयतु अश्वस्यत्वा वृष्णाः शक्ना धूपयामि देवयजने पृथिव्याः मखायत्वा मखस्यत्वा शीर्ष्णे अश्वस्यत्वा बृष्णा शक्ना धूपया मी देवयजने पृथ्विया मखायत्वा मखस्यत्वा शीर्षने मखायत्वा मखस्यत्वा शीर्षने मखायत्वा मखस्यत्वा शीर्षने दीपमंत्रो अग्निर्ज्योतिखाज्योतिखमान् रुक्मोऽवर्चसा वर्चस्वान् सहस्रदासि सहस्राय त्वा चन्द्रमामनसो जातश्चक्षोः सूर्योऽजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नैवेद्यमन्त्रौ अन्नपतेन्न नो देव्य सुखा प्रदाताजन्नो हिद्विपदे चतुपद नाभ्या आसीदंतरीक्ष शीर्षो सतत पदभ्या भूमिर्दिशा श्रोत्रात लोकाँकल्पयन् ताम्बूलमन्त्राः उतस्मास्यद्रवतस्तुरण्यताः पार्णान्नवेरनुवातिप्रगर्धिनाेवध्रजतोऽङ्कसम्पदिदधिक्रावणाः सहोर्जातरित्रताः स्वाहा फलमन्त्रः जाः फलिनीर्जा अफला अपुक्पाजाश्च पुष्पिणीः बृहस्पतिप्रसूतास्ता नो मुञ्चन्त्वग्गुहसाः दक्षिणामन्त्रौ यद्दत्तजत्परादानं जाश्च दक्षिणाः तदग्निर्वैश्वकर्मणाः स्वर्देवेखुनो दधत हिरण्यगर्भाः समवर्तताग्रे भूतस्य जाताः पतिरेक आसीत् मुते सदाधारृथिवींद मकस्य हिखाधेम आरार्तिक्य मंत्रा जे दवासो दिव्यदशस्थ प्रृथिव्यामधकादशस्थ अप्सुक्षितो महिनैकादशस्थ ते देवासो यज्ञमिमञ्जुखध्वम् आरात्रिपार्थिवग्गुरजाः पितुरप्रायिधामभिः दिवाः सदागुंसि बृहति वितिष्ठ स आत्वेखं वर्तते तमाहा इदूँ हवि प्रजनन मे अस्तु दशवीरगुँ सर्वगण स्वस्त आत्मस नि प्रजा नि पशु शोकशन्य भयस निग्न प्रजा बहुलां मे कौन्नमेतोस्मा धत् पुष्पाञ्जलिमन्त्राः यज्ञेन यज्ञमयजन्तदेवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं हनाकं महिमानाः स चन्त पूर्वे साध्याः सन्ति देवाः ॐ राजाधिराजाय प्रसह्यः साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ स्वास्ति साम्राज्यं भौज्यं स्वराज्यं वैराज्यं परमेष्ट्यं राज्यं महाराज महाधिपत्यं मयौं समंत परयाई स्यात् सार्वभौमः सार्वआयुषान् तादा परार्धातः पृथ्वीयै समुद्रपर्यन्ताया एकराडिति तदप्व्येश श्लोकोभिगीतो मरुतः परिवेशतारो मरुत्तस्य आविक्षितस्य आवक्षितस्य कामप्रेर विश्वे देवा सभासद इति ओम विश्वातः अक्षूरुतः विश्वातो मुखो अविश्वतो बाहुरुतः विश्वातः संबाभ्यांधमति संपतत्रैर्द्या भूमि जनयन देव एकाह प्रदक्षिणा मंत्रौ जे तीर्थानि प्रचरन्ति श्रेका हस्तानि खंगिणाः ते खाग्गु सहस्रयोजने वधन्वानि तन्मसि